अथ भ्रमरगीतं श्रीशुक उवाच काचिन्मधुकरं दृष्ट्वा ध्यायन्ती कृष्णसङ्गमं प्रियप्रस्थापितं दूतं कल्पयित्वेदमब्रवीत्। गोप्युवाच मधुपकितो बन्धो माश्रुशङ्घ्रिं सपत्न्याः कुचविलुलितमाला कुङ्कुमश्मश्रुभिर्णः वहतु मधुपतिस्तन्मानिनीनां प्रसादं यदुसदसि विडम्ब्यं यस्य दूतस्त्वमिद्रुक् सकृदधरसुधां स्वां मोहिनीं पाययित्वा सुमनसैव सद्यस्तत्यजेस्मान् भवादृक् परिचरति कथं तत्पादपद्मन्नुपद्मा यपिबतरुतचेता ह्युत्तमः श्लोकजल्पैः किमिह बहुषडङ्घ्रे गायसि त्वं यदूना मदिपतिमगृहाणामग्रतो न पुराणं विचयसखसखीनां गीयतां तत्प्रसङ्गः शपितकुचरुजस्ते कल्पयन्तीष्टमिष्टाः द्विभुवि च रसायां का स्त्रियस्तद्दुरापाः कपटरुचिरहास भ्रुविजृम्भस्य या स्युः चरणरज उपास्ते यस्य भूतिर्भयङ्का अपि च कृपणपक्षे ह्युत्तमश्लोकशब्दा विसृज शिरसि पादं वेद्म्यहै चाटुकारये रनुनय विदुषस्ते भेत्यदौतेर्मुकुन्दात् स्वकृतय्य विसृष्टा पत्यपत्यन्यलोका व्यसृजकृतचेताः किन्नु सन्देयमस्मिन् मृगयुरिव कपीन्द्रं विव्यते लुब्धधर्मा स्त्रियमकृतविरूपां स्त्रीजितः कामयाणां बलिमपि बलिमत्वा वेष्टयद्भंशवद्य तदलमसितसख्यैर्दुस्त्यजस्तत्कथार्थ यदुनचरितलीला कर्णपीयूषविप्लुट् सकृदतनविधूतद्वन्द्वधर्मा विनष्टाः सपदि गृहकुटुम्बं दीनमुत्सृज्य दीना बहवैव विहङ्गा भिक्षुचर्याय चरन्ति तत् वयमृतमिव जिह्म व्याहृतं श्रद्दधानः कुरीकरुतमिवाज्ञा कृष्णवद्भो हरिण्यः ददृशरसकृदेतत्तन्नखस्पर्शत्युर स्मररुजौपमन्तिन्भन्यतामन्यवार्ता प्रियसखपुनरागः प्रेयसा प्रेषितः किं वरय किमनुरुन्दे माननीयोऽसि मेऽङ्ग नयसि कथमिहास्मान् दुस्त्यजद्वन्द्वपार्श्वं सततमुरसि सौम्य श्रीर्वधूः साकमास्ते अपिबत मधुपूर्यामार्यपुत्रोऽधुनास्ते स्मरति सपितृगेहान् सौम्यबन्धुश्च गोपान् क्वचिदपि स कथान् किङ्करीणां गृणीते भुजमगुरुसुगन्धं मूर्ध्यधास्यत्कदानु भुजमगुरुसुगन्धं मूर्ध्यधास्यत्कदानु भुजमगुरुसुगन्धं मूर्ध्यधास्यत्कदानु इति भ्रमरगीतं सम्पूर्णम्।